भगवान महावीर स्वामी के 2550वें निर्वाण महोत्सव के उपलक्ष्य पर पावापुरी अहिंसा रथ यात्रा। आशीर्वाद श्वेत पिच्छाचार्य श्री 108 विद्यानंद जी मुनिराज। आशीर्वाद संत शिरोमणि आचार्य श्री 108 विद्यासागर जी महाराज। आशीर्वाद परंपराचार्य श्री 108 प्रज्ञ सागर जी महामुनिराज। रथ यात्रा का संचालन भगवान महावीर निर्वाण महोत्सव समिति रजिस्टर्ड। अध्यक्ष श्री गजराज जैन गंगवाल, मुख्य संयोजक श्री सत्यभूषण जैन, महासचिव डॉक्टर दीपक जैन। जैन धर्म के 24वें तीर्थंकर भगवान महावीर स्वामी के 2550वें निर्वाण महोत्सव के उपलक्ष्य पर श्वेत पिच्छाचार्य श्री 108 विद्यानंद जी मुनिराज के परम प्रभावक शिष्य परंपराचार्य श्री 108 प्रज्ञ सागर जी मुनिराज की पावन प्रेरणा से पावापुरी अहिंसा रथ यात्रा संपूर्ण देश भर में चलाई जा रही है, जो प्रतिदिन देश के किसी न किसी ग्राम या शहर पहुंचकर भगवान महावीर स्वामी के सिद्धांतों को पहुंचा रही है। इस दौरान भक्तों को प्रतिदिन प्रभु महावीर स्वामी की आराधना करने का अवसर प्राप्त हो रहा है। दिनांक 22 मई 2025 की सायंकालीन पावापुरी अहिंसा रथ मध्य प्रदेश के भोपाल स्थित सुखी सेवनिया के श्री दिगंबर जैन त्रिमूर्ति मंदिर अहिंसा स्थली में पहुंचा, जहां भक्तों ने प्रभु भक्ति में मुग्ध होकर सुसज्जित थालियों में दीप सजाकर प्रभु की संध्याकालीन मंगल आरती और भक्तों ने दीप अर्चना से धर्म लाभ प्राप्त किया। जय महावीर प्रभो, कौंडलपुर अवतारी, चांदनपुर अवतारी, त्रिशलानंद विभो। ओम जय महावीर प्रभो। सिद्धार्थ घरो जनों में वैभवता भारी, स्वामी वैभवता भारी। बालो ब्रह्मचारी व्रत पाल्यो तपोधारी। ओम जय। इसके बाद भक्तों ने 23 मई 2025 की प्रातःकाल की पावन बेला में मध्य प्रदेश के भोपाल स्थित सुखी सेवनिया के श्री दिगंबर जैन त्रिमूर्ति मंदिर अहिंसा स्थली में भक्तों ने प्रभु का अभिषेक एवं शांति धारा की और धर्म लाभ प्राप्त किया। इसके बाद भक्तों ने रथ में विराजमान भगवान महावीर स्वामी का उत्साह और उमंग के साथ अभिषेक किया। ओम ह्रीं श्रीं क्लीं मीं मर्यं बं मं हं सं तं पं बं बं मं मं हं मं सं सं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय। साथ ही नगर के भक्तों ने बीजाक्षरों के मंत्रों के साथ रथ में विराजमान प्रभु की शांति धारा की। ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ओम नमो रते भगवते श्रीमते पारस तीर्थंकराय द्वादश गण परवेष्टिताय शुक्ल ध्यान पवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोकमही व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत वीराय अनंत सुखाय सिद्धाय बुद्धाय त्रैलोक वशंकराय सत्य ज्ञानाय सत्यनामणे धरणेन्द्र फलामंडल मंडिताय ऋष्यार्य का श्रावक श्राप का प्रमुख चतुर्संग उपसर्ग विनाशनाय घाति कर्म विनाशनाय अघाति कर्म विनाशनाय अपवायं मृत्युम अतिकामं रतिकामं क्रोधं अग्निमयं सर्वशत्रुभयं सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराजभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वमात्मचक्रभयं सर्वपरमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारीं सर्वगजमारीं सर्वाश्वमारीं सर्वगोमारीं सर्वमहिषिमारीं सर्वधान्यमारीं सर्ववृक्षमारीं सर्वगुल्मारीं सर्वपत्रमारीं सर्वपुष्पमारीं सर्वफलमारीं सर्वराष्ट्रमारीं सर्वदेशमारीं सर्वविश्वमारीं सर्ववेतालसाग्निवयं सर्ववेदनीयं। सर्वमोहिनीयं सर्वकर्माष्टकम्। ॐ सुदर्शन चक्र विक्रम तेजो बल शौर्य वीर्य शांतिं सर्वजनानंदनं सर्वाभ्यानंदनं सर्वगोकुलानंदनं सर्वग्राम नगर खेट करवट मट्ट पत्तन द्रोण मुख संवाहनानंदनं सर्वलोकानंदनं सर्वदेशानंदनं सर्वयजमानंदनं। आज की शांति धारा करता श्रीमान श्रावक श्रेष्ठी श्रीमान मिट्टू जी सारिका जी बेटी ईसा जी आशिका जी गोलाकोट आसाम मिंटू जी उत्तम जी के स्वास्थ्य लाभ हेतु दोनों लक्ष्य के दोनों बेटियां लक्ष्य को प्राप्त करने हेतु सुख शांति समृद्धि वैभव को प्राप्त करने हेतु श्री प्रदीप जी नीतू जी प्रियांश जी सुनील जी अलका जी सुखी सामनिया भोपाल मध्य प्रदेश आदित्य सकल दिगंबर जैन समाज से समस्त देखने वाले दिखाने वाले अनुमोदना करने वाले सुख शांति समृद्धि वैभव यश कीर्ति की प्राप्ति हेतु सर्व दुखम हन हन दय दय पच पच पाच पाच कुट कुट शीघ्रम शीघ्रम यत् सुखम त्रयसु लोकेषु व्याधि व्यसन वर्जितम अभयम क्षेमम आरोग्यम स्वस्थरस्तु विधीयते। शिवमस्तु। शांति धारा करने के पश्चात भक्तों ने प्रभु चरणों में अर्घ्य अर्पित किए। वीर्यमनन्ति शक्तिं संपूजयामि महेशा निदानम्। ओम ह्रीं अभिषेकान्ते श्री वीरस्वादि वीरान्ते भुवर्गं निर्मपामति। इसके बाद नगर के भक्तों ने प्रभु महावीर स्वामी की भक्ति पूर्वक मंगल आरती की। भक्ति में झूमेंद्र बजावे बाजा, अभिषेक करे जिन राजा, भर कल सोवे जल ला करके, सुरभित सुर गंध मिला करके, सौधर्म इंद्र सरदार सिंधु सा छाजा, अभिषेक करे जिन राजा। सब भक्त इंद्र सहयोग करे, इंद्राणी मंगल पात्र धरे, मुक्तार तिनों की वृद्धि लगे रे अगुभाजा, अभिषेक करे जिन राजा। अभिषेक करे सुख मिलता है, भव कर्म मेल सब धुलता है, सन्मति एक चित फल मिली आत्म सुख आजा, अभिषेक करे जिन राजा। जिन भर जगती की नमाते शीस आत्मयत काजा, अभिषेक करे जिन राजा। तदुपरांत नगर के भक्तों ने संपूर्ण देश भर में निकाली जा रही पावापुरी अहिंसा रथ यात्रा के बारे में अपने विचार व्यक्त किए। सभी बंधुओं को सादर जय जिनेन्द्र। इस वर्ष समस्त विश्व में जैन धर्म के 24वें तीर्थंकर भगवान महावीर स्वामी का 2550वां निर्वाण महोत्सव भव्य रूप से मनाया जा रहा है। ऐसे में साधु संतों के आशीर्वाद से भगवान महावीर निर्वाण महोत्सव समिति ने पावापुरी अहिंसा रथ यात्रा का संचालन शुरू किया है। यह यात्रा देश भर में भ्रमण करके भगवान महावीर के सिद्धांत जैसे अहिंसा परमो धर्म, जियो और जीने दो का जन जन तक प्रतिपादन करेगी। आज विश्व में आवश्यकता है कि शांति बरकरार रखने के लिए भगवान महावीर के सिद्धांतों को हम पुनः स्मरण करें। ऐसे में आप सभी बंधु अपने अपने नगर, बस्ती, शहर, गांव इत्यादि में रथ यात्रा का अगवानी करके धर्मोपार्जन कर सकते हैं। आप सभी बंधुओं को फिर से सादर जय जिनेन्द्र। दर्शकों, ये पावापुरी अहिंसा रथ यात्रा संपूर्ण देश भर का भ्रमण करते हुए प्रभु महावीर स्वामी के सिद्धांतों को जन जन तक पहुंचा रही है। इस दौरान भक्तों को प्रभु की भक्ति आराधना का भी पुण्य अवसर प्राप्त हो रहा है।